अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। पश्चिमबंगालयात्रायाः अन्तिमे दिने अमितशाहः अद्य कोलकातानगरे दलस्य संघटनात्मक सुदृढतायाः समीक्षां कुर्यात्। सममेव असौ कार्यकर्तृसम्मेलने अपि स्यात् उपस्थितः। रक्षामंत्री राजनाथ सिंहः अद्य अयोध्यानगरे श्रीराममन्दिरे आयोज्यमाने प्राणप्रतिष्ठा द्वादशीति कार्यक्रमे सहभागितां समाचरेत्। मुख्यमन्त्रिणः योगी आदित्यनाथस्य उपस्थितौ मातुः अन्नपूर्णा मन्दिरस्य शिखरे ध्वजोत्तोलनं कुर्यात् रक्षामन्त्री। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य बांग्लादेशं गच्छति। तत्र ढाकानगरे बांग्लादेशस्य पूर्वप्रधानमन्त्रिपदासीनायाः बेगम खालिदा जिया इत्येतस्याः अन्तिमसंस्कारे विदेशमन्त्री भवेत् सम्मिलितः। भारतीय महिला क्रिकेट दलेन पञ्चमायां T20 इत्येतस्यां प्रतियोगितायां श्रीलंका वृन्दं पराजितं। दलनायिका हरमनप्रीत कौरः अद्भुतम् अर्धशतकं समर्जितवती। अन्ते तावत् प्रवर्तमानवर्षस्य अन्तिमं दिनम् अद्य नववर्षस्य स्वागतार्थं पर्यटनस्थलेषु पर्यटकानां सागरः। तावत् सुरक्षायाः सुदृढाः सन्ति व्यवस्थाः। साम्प्रतं वार्ताः विस्तरेण। गृहमन्त्री अमितशाहः पश्चिमबंगालस्य यात्रायां गतः अस्ति। असौ तत्र कोलकातानगरे अद्य ठनठनिया कालीबाड़ी इत्याख्ये मन्दिरे दर्शनं पूजनं च कुर्यात्। ततः परं गृहमन्त्री भाजपा इत्येतस्य दलस्य सांसदैः विधायकैः च सह समुपवेशनं समाचरेत्। सममेव अमितशाहः कोलकाता महानगर पार्टी इत्येतस्मिन् कार्यकर्तृसम्मेलने अपि सहभागितां समाचरेत्। दिल्ली बिहार निर्वाचनयोः विजयानन्तरम् अधुना भाजपादलम् आगामि वर्षस्य विधानसभा निर्वाचनेभ्यः पूर्णतया सज्जमस्ति। पश्चिमबंगालस्य यात्रायां गतः गृहमन्त्री अमितशाहः गतदिने कोलकातानगरे वार्ताहरसम्मेलनं सम्बोधितवान्। अत्रान्तरे अमितशाहः मुख्यमन्त्रिणं ममता बैनर्जी इत्येतां भृशं कट्वालोचितम्। असौ आरोपितवान् यत् ममता प्रशासनं बंगालराज्ये प्रचलितम् अनधिकृतप्रवेशं निवारयितुम् असमर्थम् अभवत्। अमितशाहः अवदत् यत् यदि राज्ये भाजपादलस्य प्रशासनं भविष्यति तर्हि अनधिकृतप्रवेशकानां बहिष्कारः भविष्यति। एक ऐसी मजबूत राष्ट्रीय ग्रिड बनाएंगे जो बंगाल से घुसपैठ को समाप्त कर देंगी। इंसान छोड़ दीजिए, परिंदा भी पैर नहीं मार पाए, इस प्रकार की एक मजबूत ग्रिड की रचना हम करेंगे और न केवल घुसपैठ रोकेंगे, सारे घुसपैठियों को चुन चुन कर भारत के बाहर निकालने का काम भी भारतीय जनता पार्टी की बंगाल सरकार करेगी। तत्रैव केन्द्रीय गृहमन्त्री अभ्यर्थितवान् यत् पश्चिम बंगाल विधानसभायाः आगामि निर्वाचने भाजपादलं बहुमतेन प्रशासनस्य निर्माणं करिष्यति। मित्रों, ये 24 से अब तक का समय भारतीय जनता पार्टी के लिए बहुत शुभंकर सिद्ध हुआ है। मुझे पूरा भरोसा है कि 2026 में बंगाल में 2/3 बहुमत के साथ भारतीय जनता पार्टी की सरकार बनेगी। ये बंगाल की जनता तय कर कर बैठी है। प्रधानमंत्री नरेंद्र मोदी ह्यः आगामि वित्त संकल्पना पत्रकम् अभिलक्ष्य चर्चां कर्तुं प्रख्यातैः अर्थशास्त्रिभिः क्षेत्रविशेषज्ञैः च सह मेलनं कृतवान्। वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या, नीति आयोगस्य उपाध्यक्ष सुमन बेरी, नीति आयोगस्य मुख्य कार्यकारी अधिकारी BVR सुब्रह्मण्यम, आयोगस्य अन्य सदस्याः, अनेके अर्थशास्त्रिणः अथ क्षेत्रीय विशेषज्ञाः एतस्मिन् उपवेशने उपस्थिताः अभवन्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या झारखण्डस्य गुमला जनपदे आयोजिते अन्ताराज्यीय जनसांस्कृतिक समागम समारोहे सहभागितां कृतवती।
एतस्मिन् अवसरे असौ जनजातीय संस्कृतेः परम्पराणाम् अथ रिक्थस्य संरक्षणाय बलं प्रदत्तवती। उक्तवती यत् युवजनाः तथा आगामि वंशक्रमाः जनजातीनां समुदायानां च परम्पराभिः संयुक्ताः भवेयुः इति अत्यावश्यकम् अस्ति। सा उक्तवती यत् जनजातीय समाजस्य परिचयस्य परम्परायाः च संरक्षणेन सह युवकाः आधुनिकविकासस्य यात्रार्थमपि द्रुतगत्या अग्रे सरन्तु। युवा पीढ़ी और भावी पीढ़ियों को जनजातीय समुदायों की परंपराओं से जोड़कर रखना बहुत आवश्यक है। जनजातीय विरासत और पहचान को सुरक्षित रखते हुए हमारे युवाओं को आधुनिक विकास की यात्रा में भी तेजी से आगे बढ़ना है। जनजातीय समाज के लोगों के अंदर बहुत कलाकृति है, उसको लोगों के सामने रखना और उनको रोजगार देना और सम्मान बढ़ाना और आत्मनिर्भर बनाना सरकार का कर्तव्य है। विदेश मंत्री डॉक्टर एस जयशंकरः अद्य बांग्लादेशस्य यात्रायां गच्छति। डॉक्टर एस जयशंकरः तत्र बांग्लादेशस्य पूर्वप्रधानमन्त्रिपदासीनायाः बेगम खालिदा जिया इत्येतस्याः अन्तिमसंस्कारे भारतस्य प्रतिनिधित्वं कुर्यात्। अवधेयं यत् बेगम खालिदा जिया इत्येतस्याः दीर्घकालिकरोगकारणेन ह्यः निधनं सञ्जातम्। पूर्वप्रधानमन्त्रिपदासीनायाः बेगम खालिदा जिया इत्येतस्याः निधने सति बांग्लादेशे त्रिदिवसीयः राष्ट्रियशोकः उद्घोषितं गतः। राजस्थानराज्यस्य प्राकृतिकपरम्परा सांभर सरोवरः देशविदेशानां पर्यटकानां भ्रमणाय प्रथमः विकल्पः जातः। 5 दिवसीय सांभर महोत्सवस्य आरम्भेन सहैव क्षेत्रे पर्यटनं तीव्रतया वर्धितम्। विगतेषु दिनेषु प्रायः 6 लक्षाधिकपर्यटकाः सांभर सरोवरं सम्प्राप्तवन्तः। यद्यपि सोमवासरे एव प्रायः 3 लक्षपर्यटकाः सरोवरस्य भ्रमणं कृतवन्तः। एतस्मिन् काले पर्यटकाः सरोवरस्य प्राकृतिकसौन्दर्यं, फ्लेमिंगो पक्षिणः च द्रष्टुम् अत्युत्सुकाः दृष्टाः। तत्रैव पर्यटनविभागस्य तत्त्वावधाने आयोजिताः साहसगतिविधयः आकर्षणकेन्द्रं जातम्। तत्रैव अद्यापि पर्यटकेभ्यः विशेषायोजनं भविष्यति इति अवधेयम्। उत्तरप्रदेशस्य अयोध्यायां भगवतः श्रीरामस्य प्राणप्रतिष्ठायाः तिथौ प्रतिष्ठा द्वादशी महोत्सवः भव्यरूपेण आचर्यते। एतस्मिन् ऐतिहासिकावसरे अद्य रक्षामन्त्री राजनाथसिंहः, मुख्यमन्त्री योगी आदित्यनाथः च रामजन्मभूमिपरिसरं प्राप्स्यतः। रक्षामन्त्री मातुः अन्नपूर्णा मन्दिरस्य शिखरे ध्वजोत्तोलनं कुर्यात् अथ श्रीरामस्य दर्शनं पूजनं च कुर्यात्। समारोहावधौ द्वौ अपि नेतारौ अंगटीला इत्येतस्मात् जनसभां सम्बोधयिष्यतः। न्यासेन आयोजिते एतस्मिन् 5 दिवसीयानुष्ठाने अशेषदेशात् श्रद्धालवः आगच्छन्ति। रामनगर्यां सुरक्षायाः व्यवस्था सुदृढतया प्रचलति अथ सम्पूर्णं वातावरणं भक्तिमयं सञ्जातम्। पंजाब राज्यस्य आम आदमी पार्टीति प्रशासनेन राज्यस्य विधानसभायां विकसित भारत जी रामजी इत्येतत् अधिनियमं विरुध्य प्रस्तावः उपस्थापितः। सममेव भाजपा नेतृत्वयुते केन्द्रप्रशासने मनरेगा इत्येतस्याः योजनायाः समापनार्थं प्रयत्नपरः आरोपः प्रख्यापितः। ग्रामीणविकास पंचायत मंत्री तरुणप्रीत सिंह सोन्दः विधानसभायाः एकदिवसीयसत्रावधौ सदने चर्चायै प्रस्तावम् उपस्थापितवान्। अत्र परामर्शः कृतं गतः यत् राज्यप्रशासनं मनरेगा इति योजनायाः अध्यर्थनाधिकारितायाः अथ पूर्णतः केन्द्रप्रायोजितसंरचनायाः स्थापनार्थं केन्द्रप्रशासनेन समम् उक्तप्रकरणे विचारः कुर्यात्। तत्रैव केन्द्रीय कृषि ग्रामीण विकास मंत्री शिवराज सिंह चौहानः पंजाब राज्ये विकसित भारत जी रामजी इत्येतस्य अधिनियमस्य विरोधे विधानसभा सत्राह्वानं संघीयाधारभूत संरचनायाः मूलभावनायाः विरोधे प्रतिपादितवान्। असौ कथितवान् यत् संविधानेन संसदे विधेः निर्माणपरः अधिकारः प्रदत्तः अस्ति। एतस्य च स्वीकरणं केन्द्रराज्ययोः उत्तरदायित्वमस्ति। केवलं विरोधाय विरोधः न, अपितु लोकतान्त्रिकः नैव च संवैधानिकः इति। एतेन सहैव वार्ता संस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।